प्रारंभः क्रियते। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्र श्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। श्रीगुरुभ्यो नमः। गतपाठे अस्माभिः अन्ते प्रत्यक्ष ज्ञानोत्पत्ति प्रक्रिया दृष्टा अस्ति। प्रत्यक्ष ज्ञानं कथम् उत्पद्यते इति। अंतःकरणावच्छिन्नः जीवः सः सर्वघटादिना सह न संबद्धः अस्ति। चैतन्यस्य अयं स्वभावः यत् स्वसंबद्धि पदार्थ प्रकाशकत्वम् इति। जीवचैतन्यस्य घटादि अवभासकत्वं वक्तव्यं चेत् घटादिना संबन्धः वक्तव्यः इति स्थितिः। तदर्थं प्रक्रिया कल्पिता। यदा चक्षुः उद्घाट्यते तदानीं चक्षुषा सन्निकृष्ट घटादिकं व्याप्नोति अंतःकरणम्। घटादि विषयदेशं प्रति चक्षुरादि इंद्रियद्वारा अंतःकरणं गच्छति। तत्र अंतःकरणस्य परिणामः जायते। सः परिणामः वृत्तिः इति उच्यते। तत्र अंतःकरणस्य भागत्रयम् अस्माभिः उक्तम्। तेषु त्रिषु भागेषु अभिव्यक्तं चैतन्यम् अपि अन्यत् अन्यत् इति निरूपितम्। इतः परं वृत्तेः प्रयोजनं निरूपणीयम् अस्ति। यदा अंतःकरणं विषयदेशं प्रति गच्छति तदा अंतःकरणस्य परिणामविशेषः जायते। सः परिणामविशेषः वृत्तिः इति पदेन कथ्यते। अस्याः किं प्रयोजनं? किमर्थं प्रत्यक्षस्थले एतादृशी वृत्तिः अभ्युपगम्यते इति एतत् निरूपणीयम् अस्ति। अद्यतनपाठे तद्वयं पश्यामः। पंक्तिं प्रथमं पठामि, ततः अनन्तरम् अर्थं कथयन् गच्छामि। अत्र च यस्मिन् पक्षे अंतःकरणावच्छिन्नः जीवः यस्मिंश्च पक्षे सर्वगतः असंगः अविद्याप्रतिबिम्बः जीवः तत्र उभयत्रापि प्रमातृचैतन्य उपरागार्थ विषयगत चैतन्य आवरणभंगार्था च अंतःकरण वृत्तिः इति पंक्तिः अस्ति। अर्थः सुलभः अस्ति। विषय जीवचैतन्यं देहे एव वर्तते। अंतःकरणावच्छिन्नः जीवः इति पक्षे तस्य घटादिना विषयेण सह संबन्धः नास्ति। घटादिना विषयेण सह संबन्धः अनया वृत्त्या सम्पाद्यते। इदमेव वृत्तेः प्रथमं प्रयोजनम्। उपरागः इति शब्दः अत्र प्रयुक्तः अस्ति। चिदुपरागः इति प्रयोगः कृतः अस्ति। उपराग शब्दस्य सम्बन्धः इति अर्थः। चैतन्यस्य विषयेण सह सम्बन्धः अपेक्षितः अस्ति। तं सम्बन्धं सम्पादयति वृत्तिः। तथा च विषयेण सह प्रमातृचैतन्यस्य सम्बन्ध संपादिका इयं वृत्तिः इति एकं वृत्तेः प्रयोजनम्। अन्यद् अपि प्रयोजनम् अस्ति। विषयः घटादिः यस्मिन् चैतन्ये अध्यस्तः अस्ति तच्चैतन्यं विषयावच्छिन्नं चैतन्यम् इति उच्यते।
विषयावच्छिन्नं यत् चैतन्यं तत् चैतन्यम् आवृणोति अविद्या। विषयावच्छिन्न चैतन्ये आवरणं वर्तते। यावत् पर्यन्तं विषयावच्छिन्न चैतन्ये विद्यमानस्य आवरणस्य निवृत्तिः न भवति तावत् पर्यन्तं घट प्रकाशः भवितुं नार्हति। यतः यदा चैतन्यम् अनावृतं भवति तदानीम् एव घटादि प्रकाशः भवितुम् अर्हति। यद्यपि सम्बन्धः अस्ति परन्तु आवरणभङ्गः नास्ति इति कृत्वा घटादीनां प्रकाशः नैव स्यात्। अतः विषयचैतन्ये विद्यमानस्य आवरणस्य भङ्गः अपि कर्तव्यः। तादृशभङ्गं सम्पादयति इयं वृत्तिः। अतः वृत्तेः प्रयोजनद्वयं। किं? जीवचैतन्यस्य विषयेण सह सम्बन्ध संपादनम् इति एकं प्रयोजनं, विषयचैतन्ये विद्यमानस्य आवरणस्य निवारणं विनाशनम् इति द्वितीयं प्रयोजनम्। इदं प्रयोजनम् इदानीम् अवच्छिन्नः जीवः इति पक्षे अभ्युपगतम्। इतः परम् अविद्या प्रतिबिम्बः जीवः इति पक्षानुसारेण प्रयोजनं निरूप्यते। पश्यन्तु, अविद्या जीवः इति पक्षे अपि ईश्वरः एव जगदुपादानम् अस्ति, जीवः उपादानं न। त्यां स्थितौ जीवः घटादीनाम् उपादानं न इति कृत्वा घटादिकं जीवे न अध्यस्तम्। सम्यक् अवगन्तव्यम् अस्ति। चैतन्यम्, ईश्वर चैतन्यं जगतः उपादानम् अस्ति। ईश्वर चैतन्ये जगति विद्यमानानां सर्वेषां पदार्थानां अध्यासः आरोपः वर्तते। जीवः यद्यपि सर्वगतः सर्वत्र वर्तते एव, परन्तु तस्मिन् जीवे अध्यासः घटादीनाम् अध्यासः नास्ति। एतद्दशायां यद्यपि घटादिना विषयेण सह सम्बन्धः अस्ति, परन्तु प्रकाशनार्थं घटादीनां प्रकाशनार्थं अपेक्षितः विशिष्टः सम्बन्धः नास्ति। तादृशं सम्बन्धं सम्पादयति इयं वृत्तिः। अतः अनवच्छिन्नः जीवः इति पक्षे अपि सम्बन्धार्था वृत्तिः अभ्युपगन्तव्या। एतावदेव न, पूर्ववत् आस्य भङ्गः अपि वृत्त्या कर्तव्यः अस्ति। अतः आवरणभङ्गार्था अपि वृत्तिः अस्मिन् पक्षे। प्रक्रिया सम्यक् अवधेया अस्ति, अन्यथा क्लेशः कदाचित् भवति। पश्यन्तु, यदा अन्तःकरणावच्छिन्नः जीवः तदा घटादिना विषयेण सर्वथा सम्बन्धः नास्त्येव। तादृशं सम्बन्धं सम्पादयति इयं वृत्तिः इति प्रथमं। ततः अनन्तरं चैतन्ये विद्यमानम् आवरणं निवारयति इति द्वितीयं प्रयोजनम्। यदा तु अविद्या प्रतिबिम्बः जीवः, तदानीम् अविद्या प्रतिबिम्बः इति कृत्वा व्यापकः जातः। व्यापकः इति कृत्वा घटादिना तस्य सम्बन्धः वर्तते, परन्तु अयं सम्बन्धः न ज्ञानस्य प्रयोजकः। घट प्रकाशनार्थम् अपेक्षितः सम्बन्धः अयं न, कश्चन विशिष्टः सम्बन्धः अस्ति, यस्मिन् सम्बन्धे सति घटादिकं प्रकाशयति जीवः। तादृशं विशिष्टं सम्बन्धं सम्पादयति इयं वृत्तिः। अतः अनवच्छिन्नः जीवः इति पक्षे अपि
प्रमातृचैतन्यस्य विषयेण सह संबंधं संपादयति वृत्तिः। एतावदेव न आवरणे विषयचैतन्ये विद्यमानम् आवरणम् अपि निवारयति, आवरणस्यापि भङ्गं करोति इति वृत्तेः प्रयोजनद्वयं प्रायः द्विवारं निरूपितमस्ति। अर्थः स्पष्टः इति प्रतिभाति। पंक्तिं पठामि, पश्यन्तु। अत्र च यस्मिन् पक्षे अन्तःकरणावच्छिन्नः जीवः, परिच्छिन्नः इति अर्थः अवगतः अनेन। अन्तःकरणावच्छिन्नः जीवः यस्मिंश्च पक्षे सर्वगतः असंगः अविद्या प्रतिबिंबः जीवः। सर्वगतः व्यापकः। किमर्थम् अविद्या प्रतिबिंबः इति कृत्वा असंगः, असंग इति कथनेन घटादीनां उपादानं कारणं न इत्येतद् अवगम्यते। असंगः अविद्या प्रतिबिंबः जीवः। तत्र उभयत्रापि पक्षद्वये अपि प्रमातृचैतन्य उपरागार्थ प्रमातृचैतन्यस्य विषयेण सह संबंधार्थ विषयगत चैतन्य आवरण भंगार्था च अंतःकरण वृत्तिः विषय चैतन्ये विद्यमानं यत् आवरणं तस्य भंगार्था वृत्तिः इति अभिप्रायः। अत्र अर्थशब्दस्य फलं प्रयोजनम् इति अर्थः। प्रमातृचैतन्यस्य उपरागः अर्थः प्रयोजनं यस्याः वृत्तेः सा वृत्तिः प्रमातृचैतन्योपरागार्था वृत्तिः। एवम् अग्रेपि अनुसन्धेयम्। इतः परं वाचस्पतिमिश्राणां मतानुसारेण वृत्तेः प्रयोजनं निरूप्यते। वाचस्पतिमिश्राणां मतानुसारेण जीवः एव जगतः उपादानम्। जीवः जगदुपादानम् इति कृत्वा घटादिना विषयेण सह सर्वदा संबन्धः अस्ति। घटादिकं पूर्वस्मिन् पक्षे ईश्वर चैतन्ये अध्यस्तमासीत्। अस्मिन् पक्षे घटादिकं ईश्वर चैतन्येन अध्यस्तं। किमर्थम्? ईश्वर चैतन्यम् उपादानं न इति कृत्वा किम् उपादानं? जीव चैतन्यम् एव उपादानम्। अतः जीव चैतन्ये एव अध्यस्तं घटपटादिकम्। तथा च घटपटादिना विषयेण सह जीवस्य सर्वदा अपि संबन्धः अस्ति। अतः संबन्धार्था वृत्तिः इति अत्र नापेक्षितम्। परन्तु आवरणस्य भङ्गस्तु अपेक्षितः अस्ति। यावत्पर्यन्तम् आवरणभङ्गः नास्ति तावत्पर्यन्तं घटादीनां प्रकाशः नैव भवति इति स्थितिः। आवरणं च अवश्यम् अभ्युपेयम्, अन्यथा सर्वदा घटादीनां भानं स्यात्। सम्यक् अवधेयम् अस्ति। घटादिना विषयेण सह मम सम्बन्धः अस्ति। अहं घटादीनाम् उपादानं कारणम्। अतः मम घटविषयेण सह सम्बन्धः सर्वदा अस्ति। सर्वदा अस्ति इति कृत्वा घटादीनां सर्वदा भानं स्यात्। भानं न अपेक्षितमस्ति इत्येतदर्थं घटादि विषयावच्छिन्ने चैतन्ये आवरणं कल्प्यते। अस्य आवरणस्य भंगार्थं वृत्तिः अपेक्षिता। तथा च यस्मिन् पक्षे जीवः जगतः उपादानं कारणं तस्मिन् पक्षे चिदुपरागार्था वृत्तिः न। जीवस्य स्वतः संबन्धः अस्ति इति कृत्वा किन्तु आवरणभङ्गार्था वृत्तिः। पंक्तिं पठामि, पश्यन्तु। यस्मिंश्च पक्षे अविद्यावच्छिन्नः सर्वगतः जीवः आवृतः तस्मिन् पक्षे जीवस्य एव जगदुपादानत्वेन संबद्धत्वात् आवरणभङ्गार्था वृत्तिः इति विवेकः। सम्यक् पक्षभेदेन वृत्तेः प्रयोजनं कथितम्। इतः परं किञ्चित् चोद्यम् आनीयते। चिदुपरागार्था वृत्तिः इति पक्षे अयं प्रश्नः क्रियते। सद्यः चिदुपरागार्था एव वृत्तिः इति
मनसि निधाय प्रश्नस्य योजनं कुर्मः तदानीमेव प्रश्नः योजयितुं शक्यते अन्यथा न शक्यते इति स्थितिः। पश्यन्तु घटादिना विषयेण सह जीवस्य प्रमातुः सम्बन्धः नास्ति। तादृशं सम्बन्धं सम्पादयति अंतःकरणम् अथवा अंतःकरणवृत्तिः। यदि तावत् अंतःकरणेन सह पूर्वमेव सम्बन्धः अस्ति तर्हि वृत्त्या सह सम्बन्धः सम्पादनीयः इति नास्ति। घटादिः विषयः बहिः वर्तते, घटादिना विषयेण सह प्रमातुः सम्बन्धो नास्ति। यदा तावत् अंतःकरणवृत्तिः जायते तदानीम् अंतःकरणया सम्बन्धः सम्पाद्यते इति स्थितिः। ये तावत् पदार्थाः अंतःकरणेन सम्बन्धि तेषां पदार्थानां तु जीवेन सह सम्बन्धार्थं पुनः अपेक्षा नास्ति। अंतःकरणेन सह ते पदार्थाः सम्बद्धाः अंतःकरणेन सह सम्बद्धाः सन्ति इति कृत्वा वृत्तिं विना एव जीवः अपि तैः सह सम्बद्धः अस्ति, जीवः तैः सह सम्बद्धः अस्ति इति कृत्वा वृत्तिं विना एव तेषां भानं स्यात् इति आक्षेपः। केषु केषु स्थलेषु आक्षेपः क्रियते इति क्रमशः पश्यन्तः गच्छामः। प्रथमं स्थलम् अस्ति धर्माधर्मादि स्थलम्। धर्मः अधर्मः इति द्वयं गुणद्वयम् इति वदामि प्रकृते। कार्यद्वयम् इति वा स्वीकुर्वन्तु। गुणद्वयं मनसि वर्तते। धर्मः इति पुनः प्रयोगं करोमि चेत् कदाचित् क्लेशः स्यात्, अतः गुणद्वयम् इति कुर्वन् अस्मि। अंतःकरणस्य परिणामविशेषः धर्मः, अंतःकरणस्य परिणामविशेषः अन्यः अधर्मः। यदा शास्त्रविहितं कर्म क्रियते तदानीम् अंतःकरणे उत्पद्यमानः गुणः एव धर्मः, अथवा अंतःकरणे जायमानः कार्यविशेषः एव धर्मः। एवं निषिद्धकर्मकरणेन जायमानः परिणामविशेषः अधर्मः इति स्वीकुर्मः। धर्म अधर्माभ्यां सह जीवस्य सर्वदा अपि सम्बन्धः अस्ति, जीवस्य सर्वदा सम्बन्धः अस्ति इति कृत्वा वृत्तिं विना धर्माधर्मयोः भानं स्यात् इति प्रथमः क्लेशः। द्वितीयः क्लेशः अस्ति शुक्तिरजतस्थले। शुक्तिरजतं यद्वर्तते तत् चैतन्येन सम्बद्धम् एव अस्ति। शुक्तिरजतं चैतन्येन सम्बद्धम् अस्ति इति कृत्वा वृत्तिं विना एव शुक्तिरजतस्थले अपि रजतस्य भानं स्यात् इति द्वितीयः क्लेशः। तृतीयः क्लेशः अस्ति ब्रह्मा व्यापकं वर्तते, व्यापकम् अस्ति इति कृत्वा अपि सम्बद्धं वर्तते, जीवेन सम्बद्धम् अस्ति इति कृत्वा पुनः ब्रह्मणः प्रकाशनार्थं वृत्तिः नापेक्षिता। जीवः स्वयमेव वृत्तिं विना ब्रह्म अपि प्रकाशयेत्। तथा च वृत्तिं विना एव अंतःकरणद्वारा धर्माधर्मादीनां सम्बन्धः अस्ति। ब्रह्मणा सह च सम्बन्धः अस्ति, शुक्तिरजतादिना सह च सम्बन्धः अस्ति इति कृत्वा वृत्तिं विना एव तेषां प्रकाशः स्यात् इति आक्षेपः क्रियते। इतः परम् आक्षेपस्य इतोपि वर्णनं कर्तव्यमस्ति। तत् एकैकस्य समाधानकथनवेलायां मया क्रियते, परन्तु संक्षेपतः इदानीम् आक्षेपनिरूपणं कृतमस्ति। पंक्तिं योजयामः। पश्यन्तु। ननु चिदुपरागार्था वृत्तिः इति पक्षे स्वतः अंतःकरणसम्बद्धानां धर्माधर्मादीनां ब्रह्मणः च वृत्तिम् अंतरेण एव
सर्वदा भानं स्यात् ब्रह्मणः धर्माधर्मादीनां च वृत्तिं विना सर्वदा भानं स्यात् किमर्थं तत्र हेतुः कथ्यते स्वतः अंतःकरण संबद्धाः इति कृत्वा स्वतः इत्यनेन क्षन्तव्यः अत्र विद्युत् गता अस्ति अहं केवलम् आडियो माध्यमेन एव पाठयामि यदा विद्युत् आगच्छति तदानीं पुनः वीडियो आन् करोमि क्षणमेकं पंक्तिपठनं क्रियते पुनः ननु चिदुपरागार्था वृत्तिः इति पक्षे स्वतः अंतःकरण संबद्धानां धर्माधर्मादीनां ब्रह्मणः च वृत्तिम् अंतरेण एव सर्वदा भानं स्यात् तत्र उच्यते न स्यात् वृत्तिं विना भानम् इति नैव भवितुम् अर्हति किमर्थं चैतन्यस्य तत्तदाकारत्वाभावात् विवरणं करोमि ततः अनन्तरं पङ्क्तियोजनं करोमि क्षणमेकम् पूर्वपक्षी यदा आक्षेपं करोति तदा किं चिन्तयति इति प्रथमम् अवगच्छामः अंतःकरणं विषयदेशं प्रति गच्छति तदानीं परिणामः वृत्तिः जायते वृत्तिं द्वारीकृत्य जीवस्य अपि विषयेण सह सम्बन्धः अस्ति तथा च जीवः विषयं प्रकाशयति इति एतावदेव सः चिन्तयति परन्तु एतावदेव न इतोपि किञ्चित् अस्ति किमस्ति इत्युक्ते प्रथमं जीवः प्रथमं वृत्तिः जीवस्य विषयेण सह सम्बन्धं सम्पादयति इति यदुक्तं तत्तु सम्यगेव परन्तु इतोपि अधिकं किञ्चित् अस्ति प्रथमं तु सम्बन्धं सम्पादयति द्वितीयम् अन्यदपि कार्यं करोति किं कार्यम् आवरणस्य निवारणं करोति तत्र विषयावच्छिन्ने चैतन्ये आवरणम् आसीत् खलु तस्य आवरणस्य निवारणं भङ्गं करोति निवारणम् इति पदं तावत् सम्यक् न भङ्गं करोति इत्येव वदामः आवरणस्य भङ्गं करोति ततः अनन्तरं घटादिषु विषयेषु स्वच्छतां सम्पादयति स्वच्छतां सम्पादयति इत्यस्य प्रतिबिम्बग्रहण योग्यं करोति इति अर्थः प्रतिबिम्बं ग्रहीतुम् असमर्थाः घटपटादयः तेषु घटपटादिषु प्रतिबिम्बग्रहणार्थं योग्यतां सम्पादयति तथा च स्वच्छता सम्पादनम् इति तृतीयं कार्यं क्रियते प्रथमं तु सम्बन्ध सम्पादनं द्वितीयम् अग्न आवरणस्य भङ्गः तृतीयं स्वच्छतायाः सम्पादनम् इति इदं लोके अपि दृष्टम् अस्ति परिभाषा ग्रन्थं ये पठितवन्तः सन्ति तेषां कृते अवगतम् एव भवति यथा स्वच्छं जलम् अस्वच्छ कुड्यादौ संस्थाप्यते तदा कुड्याम् अपि प्रतिबिम्बग्रहण योग्यता आयाति एवमेव कुड्यं नाम भित्तिः इत्यर्थः एवमेव यदा घटादयः सम्बद्धाः तदा तेषु घटादिषु प्रतिबिम्बग्रहण योग्यता आयाति यदा प्रतिबिम्बग्रहण योग्यता आयाति
तदानीं तत्र घटादौ जीवस्य प्रतिबिम्बो भवति। इदानीं जीवस्य प्रतिबिम्बः घटादिषु जातः, तदानीं जीवः घटं प्रकाशयति इति एतावती प्रक्रिया अस्ति। पुनः पश्यन्तु, प्रथमं सम्बन्धः सम्पाद्यते, ततः अनन्तरम् आवरणस्य भङ्गः क्रियते, ततः अनन्तरं स्वच्छता सम्पादनं क्रियते, ततः अनन्तरं तत्र जीवस्य प्रतिबिम्बो भवति, पश्चात् जीवेन घटस्य प्रकाशनं क्रियते इति एवं प्रक्रिया। तथा च प्रकृते प्रदर्शितेषु स्थलेषु एतत्त्रयं कार्यं न सिद्ध्यति इति कृत्वा वृत्तिं विना भानं न संभवति। प्रथमं तावत् ब्रह्मणः स्थले स्वीकुर्मः। ब्रह्मा जीवेन सह सम्बद्धं वर्तते, अतः ब्रह्मणः प्रकाशनं वृत्तिं विना भवतु इति प्रथमम् आक्षिप्तमासीत्। तत्र उच्यते सत्यं यद्यपि ब्रह्मणा सह जीवस्य सर्वदा सम्बन्धः अस्ति, तन्न निवार्यते, परन्तु ब्रह्मणि आवरणं वर्तते, तस्य आवरणस्य भङ्गः अपेक्षितः अस्ति। यावत्पर्यन्तम् आवरणभङ्गः न भवति तावत्पर्यन्तं ब्रह्मणः प्रकाशः न भवति। अतः आवरणभङ्ग संपादनार्थं वृत्तेः अपेक्षा अस्ति। परन्तु यथा घटपटादिषु स्वच्छता संपादनम् अपेक्षितमासीत्, तद्वद् अत्र स्वच्छता संपादनं नास्ति। किमर्थम्? इदं चैतन्यं ब्रह्म चैतन्यं स्वप्रकाशं वर्तते, अतः तत्र स्वच्छता संपादनम् इति पुनः नापेक्षितमस्ति। स्वच्छता संपादनं केवलं घटपटादिषु अपेक्षितमस्ति, अतः स्वच्छता संपादन रूपं कार्यं तु अत्र नैव क्रियते। तथा च ब्रह्मणः भानं वृत्तिं विना कुतः न भवति इति प्रश्नस्य समाधानम् आवरणम् अस्ति, आवरणम् अस्ति इति कृत्वा ब्रह्मणः भानं न भवति इति। द्वितीयं स्थलं तेन प्रदर्शितम् आसीत् शुक्तिरजतस्थलं। शुक्तिरजतस्थले एकम् अवधेयं वर्तते, यस्मिन् चैतन्ये रजतम् अध्यस्तं वर्तते, तत् चैतन्यं रजतावच्छिन्नं चैतन्यम् इति कथ्यते। यस्मिन् चैतन्ये रजतस्य अध्यासः जातः अस्ति, तत् चैतन्यं रजतावच्छिन्नं चैतन्यम्। रजतावच्छिन्ने चैतन्ये आवरणं नास्ति। आवरणं कुतः कल्प्यते? यदि कदाचित् भानं नास्ति इति स्थितिः, तस्य भान अभावस्य उपपादनार्थम् आवरणं कल्प्यते। प्रकृते तु यदा रजतम् अस्ति तदा अवश्यं प्रतीयते, अतः रजतावच्छिन्न चैतन्ये आवरणस्य कल्पना नास्ति। तथा च रजतम् अनावृते रजतावच्छिन्न चैतन्ये कल्पितम् अस्ति। इतः परं तेन रजतेन सह यद्यपि जीवस्य सम्बन्धः अस्ति, सम्बन्धः नास्ति इति मया न उच्यते। आवरणस्य भङ्गः अपेक्षितः इत्यपि न उच्यते, यतः आवरणमेव नास्ति। परन्तु रजते प्रतिबिम्बग्रहण योग्यता नास्ति। प्रतिबिम्बग्रहण योग्यता संपादनार्थं वृत्तिः अभ्युपेया। अत्रापि कश्चन विशेषः अस्ति। रजतं प्रातिभासिकं, प्रातिभासिकं रजतं वृत्त्या न विषयीकर्तुं शक्यते इति स्थितिः। अतः शुक्तिरजतस्थले न अंतःकरणवृत्तिः अभ्युपगम्यते, किन्तु अविद्यावृत्तिः अभ्युपगम्यते। तथा च अनावृते चैतन्ये अनावृते रजतावच्छिन्न चैतन्ये आरोपितं रजतं, तेन सह संबद्धः वर्तते जीवः। परन्तु यदि वृत्तिः नास्ति तर्हि
रजते स्वच्छता नायाति। स्वच्छता नायाति इत्यस्य प्रतिबिंबग्रहणयोग्यता न आयाति। अतः प्रतिबिंब ग्रहण योग्यता संपादनार्थम अवश्यं वृत्तिः अभ्युपगन्तव्या। सा च वृत्तिः अविद्या वृत्तिः न तो अंतःकरण वृत्तिः। इतः परं धर्माधर्मादिस्थले द्रष्टव्यमस्ति। धर्माधर्मादिकं तावत् आवृतम् इति वदामः अथवा तद्विषये आवृतम् इति वदामः अथवा अस्वच्छम् इति वदामः। धर्माधर्मादिकम् अस्वच्छम् अतः तद्विषये भानं नास्ति। अथवा धर्माधर्मादिकम् आवृतं वर्तते आवृतम् अस्ति इति कृत्वा धर्माधर्मादीनां भानं कदापि न भवति। धर्माधर्मादीनां वृत्तिं विना भानं स्यात् इति प्रश्नः कृतः आसीत्। समाधानं तु इदं वृत्तिं विना भानं स्यात् इति समीचीनं न। किमर्थं धर्माधर्मादिकम् आवृतम् अथवा धर्माधर्मादिकम् अस्वच्छम् अस्वच्छम् आवृतम् इति कृत्वा तत् न प्रकाशते वृत्तिं विना। वृत्ति दशायां प्रकाशते इत्यादिकमपि नैव चिन्तनीयम् अस्ति। वस्तुतः इदं समाधानम् अत्र कथितम् आचार्यैः। अस्माभिः परिभाषादौ तु समीचीनं समाधानम् अवलोकितमस्ति। धर्माधर्मादयः तावत् अयोग्याः अयोग्याः इति कृत्वा चैतन्येन नैव प्रकाश्यन्ते इति। तथा च धर्माधर्मादि विषये ज्ञानं नैव भवति, प्रत्यक्ष ज्ञानं नैव भवति इति सिद्धम्। एतेन निरूपणेन यत्र तावत् आवरणं नास्ति, यत्र तावत् पूर्वमेव स्वच्छता अस्ति, तत्र वृत्तिं विना एव भानम् इति अंशः सिद्धः भवति। कुत्र? सुख दुःखादौ। सुखं दुःखं सर्वं वृत्तिं विना एव प्रकाशितं भवति। किमर्थम्? यतः सुखं दुःखम् अंतःकरणस्य धर्मः। अंतःकरणस्य धर्मः इति कृत्वा चैतन्येन तस्य सम्बन्धः वर्तते। सम्बन्धः अस्ति इति एतावदेव न, चैतन्य प्रतिबिंब ग्रहण योग्यता च सुखे दुःखे च वर्तते। तथा च सुख दुःखादिकं चैतन्येन संबद्धं स्वच्छं च। अतः वृत्तिं विना एव घटपट वृत्तिं विना एव सुख दुःखादीनां प्रकाशः भवति। एवं निरूपणेन किं किम् आगतम् इति तात्पर्यतः संग्रह्य उच्यते। ब्रह्मणः तावत् वृत्तिं विना भानं नास्ति, आवरणम् अस्ति इति कृत्वा अनावृत चैतन्ये आरोपितं यत् रजतं तस्य वृत्तिं विना भानं नास्ति अस्वच्छत्वादेव। धर्माधर्मादेः तावत् अस्वच्छत्वाद् वा आवृतत्वाद् वा भानं नास्ति। सुख दुःखादयः तावत् स्वच्छाः वर्तन्ते, अनन्तरं सम्बद्धाश्च सन्ति, तेषु आवरणं च नास्ति इति कृत्वा सुख दुःखादीनां स्वतः एव वृत्तिं विना भानं भवति। महत् निरूपणं जातम्। इतः परं पङ्क्तियोजनं कुर्वन्तः गच्छामः। प्रश्नं पठित्वा एव समाधानं कथयामि। ननु चिदुपरागार्था वृत्तिः इति पक्षे स्वतः अंतःकरणसम्बद्धानां धर्माधर्मादीनां ब्रह्मणः च वृत्तिम् अन्तरेण एव सर्वदा भानं स्यात्। समाधानं कथयति न स्यात्। किमर्थं? चैतन्यस्य तत्तदाकारत्वाभावात् तत्तदाकारत्वाभावात् इत्यस्य स्वप्रतिबिम्बेत्यादि सम्बन्धेन धर्मादि सम्बन्धाभावात् इति अभिप्रायः। तदभावश्च इदानीं तत्तदाकारत्वं नास्ति इति उक्तं खलु, तत्र कारणमुच्यते। तदभावश्च स्वच्छे अपि ब्रह्मचैतन्ये आवरणात्
ब्रह्मचैतन्यम् आवृतमस्ति, अतः चैतन्यस्य ब्रह्माकारता नास्ति। अग्रे अनावृते अपि शुक्तिरजतादौ अस्वच्छत्वात्। शुक्तिरजतादिकं यद्यपि अनावृत चैतन्ये एव अध्यस्तमस्ति, परन्तु शुक्तिरजतादिकम् अस्वच्छमस्ति, अतः तस्य शुक्तिरजतादेः वृत्तिं विना भानं नास्ति। धर्माधर्मादौ तु अस्वच्छत्वाद् आवृतत्वाद् वा यत्किमपि वक्तुं शक्यते। अस्वच्छत्वाद् वा अस्वच्छत्वाद् धर्माधर्मादेः भानं नास्ति इति वक्तुं शक्यते, अथवा आवृतत्वाद् धर्माधर्मादीनां भानं नास्ति इति वक्तुं शक्यते। यत्किंचित् उच्यतां क्लेशो नास्ति। मया कथनवेलायां प्रायः उभयमपि हेतुः इति कथितं चेत् तत् त्यजन्तु। उभयोर्मध्ये यत्किंचित् अपि हेतुत्वेन भवितुमर्हति। अग्रे तेन स्वच्छे अपि आवृते प्रमाणवृत्त्या तदाकारता प्रमाणवृत्त्या आयाति। पठामः। अनावृते अपि अस्वच्छे शुक्तिरजतादौ अविद्यावृत्त्या तदाकारता। यद्यपि शुक्तिरजतादिकम् अस्वच्छं, यदा अविद्यावृत्तिः भवति तदानीं स्वच्छता सम्पाद्यते। अग्रे अनावृते स्वच्छे तु सुखदुःखादौ स्वतः इति। अनावृते सुखदुःखादौ तु स्वतः एव इति न अंतःकरण संबद्ध मात्रेण भान प्रसंगः। अंतःकरण संबंधः अस्ति इति तावता एव वृत्तिं विना भानं भवतु इति नैव आक्षेप्तव्यम्। इतः परम् अन्यः प्रश्नः, विषयाः इतः परं सुलभाः सन्ति। ब्रह्मणः कथम् आवरणं कल्प्यते? ब्रह्म सर्वज्ञम् अस्ति, सर्वज्ञं ब्रह्म आवृतम् इति कथं निरूप्यते इति। ब्रह्म स्वं प्रति आवृतम् इति नैव अभिप्रायः अस्ति, किन्तु जीवे विद्यमानं यत् अज्ञानं तद् विषयतया आवृतम् इति कथ्यते। सुलभमस्ति। ब्रह्म स्वयं आवृतम् इति अभिप्रायः न, जीवे अज्ञानमस्ति, तादृश अज्ञानस्य विषयः ब्रह्म इति कृत्वा आवृत व्यवहारः क्रियते। पंक्तिं पठामि। ननु ब्रह्मणः कथम् आवरणं निरवध्य स्वप्रकाशत्वेन सर्वज्ञत्वात् सत्यम् अर्धम् अंगीकरोति। सत्यम् इति पदम् अर्धांगीकारे प्रयुज्यते, बाढम् इति पदं पूर्णांगीकारे प्रयुज्यते। सत्यं ब्रह्मणः आवरणं न भवति इति यदुक्तं तत् सत्यं, परन्तु ब्रह्मणः स्वं प्रति आवरणं नास्ति इति तावदेव सत्यं, परन्तु जीव अज्ञान विषयत्वेन तु आवृतम् इति कथनं सम्यगेव। तदेव कथितं स्वसंबद्ध सर्वभासकतया सर्वम् अपि। पुनः पठामि, अन्यथा पठितं। स्वसंबद्ध सर्वभासकतया सर्वज्ञम् अपि अंतःकरणावच्छिन्न जीव अज्ञान विषयतया आवृतम् इति व्यपदेशात्। प्रायः पंक्ति पूर्वपक्षः न पठितः इति भाति, पुनः पठित्वा अर्थम् अवगच्छामः। ननु ब्रह्मणः कथम् आवरणम् इति प्रश्नः। निरवध्य स्वप्रकाशत्वेन सर्वज्ञत्वात् सत्यं स्वसंबद्ध सर्वभासकतया सर्वज्ञम् अपि अंतःकरणावच्छिन्न जीव अज्ञान विषयतया आवृतम् इति व्यपदेशात्। सर्वज्ञं ब्रह्म किमर्थं स्वसंबद्धं सर्वं प्रकाशयति इति कृत्वा, अतः स्वं प्रति तु आवरणं नास्ति, परन्तु अंतःकरणावच्छिन्नः यः जीवः तस्मिन् यत् अज्ञानं वर्तते तस्य अज्ञानस्य विषयः भवति ब्रह्मचैतन्यम्, अतः आवृतम् इति पदेन व्यपदिश्यते, आवृतम् इति कथ्यते। तस्मात् निगमनं कुर्वन्ति। तस्मात् ब्रह्मा जगदुपादानम् इति पक्षे चिदुपरागार्थ आवरणभङ्गार्थ च वृत्तिः। वृत्तेः प्रयोजनद्वयं, यत्र ब्रह्म जगतः उपादानं, जीवोपादानत्व पक्षे तु आवरणभङ्गार्थ एव। जीवः उपादानम् इति पक्षे आवरणभङ्गः एव वृत्तेः प्रयोजनम्।
इतः परम् अन्यः प्रश्नः क्रियते, एकम् एव अज्ञानं वर्तते, इदम् एकम् अज्ञानं यदा घटादिज्ञानं जायते तदानीं नष्टं भवति। पश्यन्तु, जगति विद्यमानम् अज्ञानम् एकमेव, अनेकं न। जगति विद्यमानम् एकम् अज्ञानं यदा घटादिज्ञानं जायते तदानीं नष्टं भवति। इदानीमेव अस्माभिः पठितम् आवरणभङ्गः इत्यनेन। तथा च यदि अज्ञानस्य घटादिज्ञानेन नाशः स्यात् तर्हि सद्यो मोक्षः इति आक्षेपः भवति। किमर्थम्? इदानीम् अज्ञानम् अस्ति इति कृत्वा अस्माकं मोक्षः नास्ति। यदा तु घटादिज्ञानं जायते तदानीम् अज्ञानं नष्टं भवति। अज्ञानं नष्टं चेत् अस्माकं सर्वेषामपि मोक्षः स्यात् इति प्रथमः क्लेशः। तत्र एव यदि प्रतिजीवम् अज्ञानं भिद्यते इति स्वीक्रियते तर्हि अपि समानः क्लेशः। मम एकम् अज्ञानं वर्तते, चैत्रस्य अपरम् अज्ञानं वर्तते इति पक्षे अपि समानः क्लेशः भवति। कथं? यदा अहं घटं पश्यामि तदानीं घटे विद्यमानं यत् अज्ञानम् अथवा घटावच्छिन्नं चैतन्यं यदस्ति तत्र विद्यमानम् अज्ञानं नष्टं। जगति विद्यमानम् अज्ञानम् एकमेव खलु, ज्ञानेन तस्य विनाशः जातः। विनाशः जातश्चेत् इदानीम् अस्माकं मोक्षः प्रसज्येत, मोक्षः स्यात् इति आक्षेपः। पंक्तिं पठामि, पश्यन्तु। ननु एकेन एव घटादिज्ञानेन आवरणस्य भंगे सद्यो मोक्ष प्रसंगः अज्ञानस्य एकत्वात् नानाज्ञानपक्षे अपि एकस्य जीवस्य एकाज्ञानोपाधित्वात्। नानाज्ञानपक्षे अपि अयमेव दोषः। एकं पुरुषं प्रति अथवा एकां व्यक्तिं प्रति, एकां व्यक्तिम् एकं पुरुषम् इति मास्तु, एकं जीवं प्रति इति वदामः। एकं जीवं प्रति एकम् अज्ञानम् इति स्वीकृतमस्ति। तद् अज्ञानं यदा नष्टं भवति तदानीं मोक्षः इति आक्षेपः। तदानीम् उच्यते न। अत्र उदाहरणं प्रथमं निरूपयामि, ततः अनन्तरम् अत्र अन्वयं करोमि। अग्निः वर्तते, अग्नेः दाहकत्वशक्तिः वर्तते। यदा चन्द्रकान्तमणिम् अग्नौ स्थापयामि तदानीम् अग्नौ विद्यमानं यत् दाहकत्वं तत् प्रतिबध्यते। यदा तावत् तस्मिन् अग्नौ उत्तेजक सूर्यकान्तमणेः स्थापनं क्रियते तदानीं पुनः दाहकत्वशक्तिः आयाति, अग्निः दहनं करोति। अत्र यदा तावत् सूर्यकान्तमणेः अभावः भवति तदानीम् एव अग्नौ विद्यमान दाहकत्वशक्तेः प्रतिबन्धं करोति चन्द्रकान्तमणिः। यदा तावत् सूर्यकान्तमणिः स्थाप्यते तदानीं प्रतिबन्धं नैव करोति। तथा च सूर्यकान्तमण्यभावदशायाम् एव चन्द्रकान्तमणिः प्रतिबन्धति। यदा तावत् सूर्यकान्तमणिः वर्तते तदानीं प्रतिबन्धं न करोति इति सिद्धं भवति। एवमेव प्रकृते अपि यदा घटादि विषयेण सह संबंधः जायते तदानीं वृत्त्या अज्ञान विनाशः क्रियते इति न। किमर्थं तथा उच्यते? यतः ज्ञानं यद्वर्तते तत् घटविषयकम्, अज्ञानं मूलाज्ञानं ब्रह्मविषयकम्। ज्ञान
समान विषयकत्वं यदि अस्ति तर्हि एव निवर्त्य निवर्तक भावः सिद्ध्यति। एकम् अज्ञानं घट विषयकम् अस्ति। यदा घट विषयकं ज्ञानं जायते तदानीं घट विषयकस्य अज्ञानस्य निवृत्तिर्भवति। प्रकृते यदा मया घटः दृश्यते तदानीं घटवृत्तिः घटाकारा वृत्तिः अस्ति। सा घटाकारा वृत्तिः अज्ञानस्य विनाशं कर्तुं न शक्नोति। किमर्थं न शक्नोति? यतः अज्ञानं ब्रह्म विषयकं वृत्तिस्तु घट विषयिणी। अतः अज्ञानस्य विनाशः इति न। किन्तु यथा चंद्रकांतमणिः सूर्यकांतमण्यभावदशायाम् एव प्रतिबंधं करोति स्म, एवमेव यदा वृत्तिः नास्ति घटादि विषयिणी तदानीम् एव आवरण रूपं कार्यं करोति अविद्या। सम्यक् अवगच्छामः। चंद्रकांतमणिः प्रतिबंधं करोति। कदा प्रतिबंधं करोति? यदा उत्तेजक सूर्यकांतमणिः नास्ति तदानीम्। एवमेव अज्ञानेन घटावच्छिन्न चैतन्यस्य आवरणं जायते। कदा जायते? यदा घटादि विषयिणी वृत्तिः नास्ति तदा जायते। यदा तु घटादि विषयिणी वृत्तिः जायते तदानीम् आवरणं न करोति अज्ञानम्। आवरणं कुतः न करोति? यतः वृत्तिदशायाम् एव आवरणं करोति इति अस्माभिः स्थापितमस्ति। यथा चंद्रकांतमणिः सूर्यकांतमण्यभाव विशिष्टः एव प्रतिबंधं करोति, एवमेव प्रकृते अपि अज्ञानं घटादि विषय चैतन्ये विद्यमानं यदा वृत्तिर्नास्ति वृत्त्यभावदशायाम् एव आवरणं करोति। यदा तु वृत्तिः नास्ति तदानीम् आवरणरूपं न करोति। तथा च आवरणरूपं यथा न स्यात् तथा करोति वृत्तिः। एतस्मिन् पक्षे ज्ञानेन घटादि ज्ञानेन आवरणस्य निवृत्तिः इति न, आवरणस्य अभिभवः इति स्वीक्रियते। अभिभवः नाम आवरणरूपं कर्तुम् अज्ञानं न पारयति इति अभिप्रायः। पंक्तिं पठामि। पंक्ति पठन वेलायामेव अपेक्षितम् अंशम् इतोपि योजयामि। पश्यन्तु। उत्तेजकेन मणेः इव, एतावानेव दृष्टान्तभागः। उत्तेजकेन मणेः इव वृत्त्या आवरणस्य अभिभवाङ्गीकारात् तथा च प्रमाणजन्य अंतःकरण वृत्त्यभाव सहकृतम् अज्ञानं सति भात्यपि वस्तुनि नास्ति न भाति इति अतीति जनन समर्थम् आवरणम् इत्युच्यते। पश्यन्तु। नास्ति न भाति इति प्रतीतिं जनयति अज्ञानम्। कदा प्रतीतिं जनयति? वृत्त्यभावः यदा अस्ति तदानीं। यथा पूर्वं दाहं प्रतिबध्नाति। कदा प्रतिबध्नाति? यदा सूर्यकांतमणिः नास्ति तदानीम्। एवमेव वृत्त्यभावदशायाम् अज्ञानं न भाति नास्ति इति एतादृश प्रतीतिं जनयति। इदमेव आवरणम् इति पदेन कथ्यते। अग्रे वृत्तौ जातायां तु यदा वृत्तिः जायते तदानीम् अवच्छेदक अभावात्। अवच्छेदकं किम् इत्युक्ते अभावः।
वृत्त्यभावः एव अवच्छेदकं तत् नास्ति इति कृत्वा वृत्तौ जातायां तु अवच्छेदक अभावात् विद्यमानम् अपि अविद्यमान समम् एव इति न स्वकार्य समर्थम स्वकार्यं नाम आवरण रूपं कार्यं तत्समर्थम अज्ञानं तेन अभिभूतम् इत्युच्यते कार्यं कर्तुम् असमर्थम् इति कृत्वा वृत्त्या अभिभूतम् अज्ञानम् इति कथ्यते। अत्र अवच्छेदक अभावात् विद्यमानम् अपि इति कथितमस्ति खलु। तत्र अवच्छेदकम् इति कथनं कृतमस्ति, तस्य ईषद् विवरणं क्रियते, पश्यन्तु। अज्ञानं वृत्त्यभावदशायां नास्ति न भाति इति प्रतीतिं जनयति। अज्ञानं जनयति, अज्ञाने जनकता अस्ति, अज्ञाने जनकता या वर्तते तस्याः जनकतायाः अवच्छेदकं भवति वृत्त्यभावः इति। पुनः वदामि, अज्ञानं नास्ति न भाति इति प्रतीतिं जनयति। अज्ञाने जनकता वर्तते, इयं या जनकता वर्तते सा जनकता वृत्त्यभावेन अवच्छिन्ना, तथा च वृत्त्यभावः जनकतायाः अवच्छेदकः भवति। यदा तावत् वृत्ति तदानीम् अवच्छेदकः नास्ति, अवच्छेदकः नास्ति इति कृत्वा नास्ति न भाति इति प्रतीतिं नैव जनयति। तथा च अवच्छेदक अभावात् इत्यस्य अर्थः समीचीनतया निरूपितः भवति। पश्यन्तु, पंक्तिं पुनः पठामि। वृत्तौ जातायां तु अवच्छेदक अभावात् विद्यमानम् अपि अविद्यमान समम् एव इति न स्वकार्य समर्थम् अज्ञानं तेन अभिभूतम् इत्युच्यते। तेन इति कथनस्य असमर्थ हेतुना इति अभिप्रायः। इतः परम् अन्यः एकः प्रश्नः क्रियते। प्रायः अन्यः प्रश्नः निरूपणीयः चेत् समयः अधिकः अपेक्षितः भवति, अतः अत्रैव समापनं कुर्मः इति भाति। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदांत शास्त्र श्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्।